अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। G7 इति शिखरसम्मेलनमञ्चे प्रधानमन्त्रिणा नरेन्द्रमोदिना ग्लोबल साउथ इत्येतदालक्ष्य वचनविशेषः ख्यापितः। प्राक्तनं चिन्तनं परित्यज्य अग्रे सर्तुम् अथ सहभागितां कर्तुम् असौ परामृष्टवान्। परस्परं विश्वासः एव अद्यत्वे सर्वतः विशिष्टः रणनीतिकनिधिः इति विज्ञापितवान् प्रधानमन्त्री मोदी। प्रधानमन्त्री नरेन्द्र मोदी G7 इत्यत्र सत्रे उत्थापितवान् होर्मुज़ स्ट्रेट् इति सम्बद्धानां सामुद्रिकयात्रिणां सुरक्षाप्रकरणम्। प्रधानमन्त्री मोदी कथितवान् यत् भारतं करोति पश्चिमैशिया क्षेत्रे शान्तिप्रयासानां प्रगतेः स्वागतम्। दीर्घकालेभ्यः लम्बितां किशौ इति बहुउद्देशीय सेतुबन्धपरियोजनाम् अभिलक्ष्य जाता सहमतिः। गृहमन्त्रिणः अमितशाहस्य अध्यक्षतायां समाचरिते उपवेशने 6 राज्यैः सहमतिपत्रेषु हस्ताक्षराय अभिव्यक्ता सहमतिः। संयुक्तराज्य अमेरिका ईरान शान्ति सन्धिपराः अनुबन्धाः शीघ्रमेव करिष्यन्ते सार्वजनिकाः। ईरान देशस्य परमाणु कार्यक्रमे अथ हिज़्बुल्लाह इस्राएल संघर्षे निरुद्धं प्रकरणम्। अपि च क्रीडावार्तायां भारत अफगानिस्तान दलयोः मिथः एकदिवसीया द्वितीया स्पर्धा अद्य। शुभमन गिल इत्येतस्य नेतृत्वे श्रृङ्खलां जेतुं क्रीडाङ्गणम् अवतरेत् भारतीयं दलम्। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी G7 इति शिखरसम्मेलने नूतन सहभागिता स्थापनम् अन्ताराष्ट्रियस्तरे ऐक्यभावस्य पुनर्निर्माणम् इत्येतस्मिन् विषये आयोजिते अभियानपरे सत्रे सहभागं कृतवान्। परस्परं सम्बद्धताक्रमे विश्वे अन्ताराष्ट्रिय सहभागितानां च क्रमे असौ विश्वासमाहात्म्यं सबलम् उत्थापितवान्। प्रधानमन्त्री मोदी उक्तवान् यत् विश्वेन दातृस्वीकर्तृ चिन्तनम् अतिक्रम्य समानताधृतां किंवा ऐक्यभावाधृतां सहभागितां प्रति अग्रे भवितव्यम्। असौ विज्ञापितवान् यत् भारतेन सर्वथा एव मानवता प्रथमम् इत्येतस्याः नीतेः पालनं कृतमस्ति, या हि भारतस्य नेतृत्वे अन्ताराष्ट्रिय सौरोर्जा सहमतिम्, आपत्प्रतिरोधि अवसंरचना संघटनं, जीवनाभियानं, मातृनाम्ना वृक्षः इत्येतादृशान् पदक्षेपान् प्रदर्शयति। प्रधानमन्त्री एतदपि उक्तवान् यत् भारतस्य अन्ताराष्ट्रिय सहमतिपरं चिन्तनं प्राचीनदर्शने वसुधैव कुटुम्बकम् इत्येतस्मिन् आधारितमस्ति। अन्ते च असौ उक्तवान् यत् भारतं सततं समावेशी वैश्विकविकासम् अग्रे संवर्धयितुं सर्वथा प्रतिबद्धमस्ति इति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी G7 इत्येतस्मिन् मञ्चे होर्मुज़ स्ट्रेट् इति सम्बद्धानां सामुद्रिकयात्रिणां सुरक्षाप्रकरणम् उत्थापितवान्। प्रधानमन्त्री मोदी कथितवान् यत् भारतस्य दृढविश्वासः अस्ति यत् विश्वस्य विभिन्नेषु स्थानेषु प्रवर्तमानानां संघर्षाणाम् अथ युद्धानां स्थायि समाधानं संवादेन, रणनीतिमाध्यमेन अथ अन्ताराष्ट्रिय सहयोगेन एव सम्भवम् अस्ति। प्रधानमन्त्री G7 इत्येतस्य सम्मेलनस्य आउटरीच इति सत्रं सम्बोधितवान्, यत्र संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्येषः अपि सम्मिलितः आसीत्। अवधेयं यत् प्रधानमन्त्रिणः मोदिनः एतद् वक्तव्यं तस्याः घटनायाः कतिदिनानन्तरं समागतं यत्र ओमान स्थलं निकषा सामुद्रिकक्षेत्रे कृतङ्गते एकस्मिन् संयुक्तराज्य अमेरिकीय आक्रमणे वाणिज्यिकपोते स्थितानां भारतीय नाविकानां निधनम् अभवत्।
तावत् प्रधानमन्त्री कथितवान् यत् भारतं पश्चिमैष्या क्षेत्रे शान्तिप्रयासानां प्रगतेः सदैव स्वागतं करोति। फ्रांस देशस्य एवियन् स्थले आयोज्यमाने G7 इति शिखरसम्मेलने प्रधानमन्त्रिणः नरेन्द्रमोदिनः अथ संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य मध्ये महत्त्वपूर्णं द्विपक्षीयम् उपवेशनम् अद्य समाचरितं स्यात्। गते 16 मासावधौ नेतृद्वयमध्ये समाचर्यमाणं प्रथमम् एतदुपवेशनं तादृशे समये समाचरति यदा वैश्विकार्थव्यवस्था अनिश्चिततां सम्मुखीकरोति। पश्चिमैष्या क्षेत्रे संघर्षस्थितिः अस्ति। अथ भारत संयुक्तराज्यामेरिकादेशयोः मध्ये गताः व्यापारसन्धिः निर्णायकचरणे अस्ति। एतेन सममेव प्रधानमन्त्री नरेन्द्र मोदी अद्य जर्मनी देशस्य चान्सलर् पदासीनेन फ्रेडरिक मर्ज इत्येतेन समम् अपि द्विपक्षीयां मन्त्रणां कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी एवियन् इत्यत्र शिखरसम्मेलनम् अतिरिच्य कनाडा देशस्य प्रधानमन्त्रिणं मार्क कार्नी इत्येतं मिलितवान्। उभाभ्यां नेतृभ्यां द्विपक्षीयसम्बन्धेषु जातायाः उल्लेखनीयप्रगतेः समीक्षा कृता। सहैव व्यापारोर्जा नवाचार शिक्षा सम्पर्कादीनाम् इतोपि दृढीकरणार्थम् उपायाः चर्चिताः। अत्रावसरे कनाडा देशस्य प्रधानमन्त्री उक्तवान् यत् अस्माकं द्विपक्षीयसम्बन्धेषु उत्तमा प्रगतिः जायमाना अस्ति। सहैव असौ आशां प्रकटितवान् यत् देशयोः मिथः व्यापारः एतस्य वर्षदशकस्य अन्तिमं यावत् द्विगुणितः जायेत इति। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् भारत कनाडा मुक्तव्यापारसहमतिम् आलक्ष्य अत्युत्साहः अस्ति। सहैव प्रधानमन्त्रिणा मोदिना आशा प्रकटिता यत् ऊर्जा सुरक्षा प्रकरणे कनाडा देशः बृहत्तमः सहभागी देशः भवितुम् अर्हति। हम बायलैटरल रिलेशंस को लेकर के भी और अंतर्राष्ट्रीय परिस्थितियों के संबंध में भी खुलकर के अपने विचार रखते रहे हैं और हमने एक अच्छी परिस्थिति में एक मित्र देश के रूप में बहुत प्रगति हो रही है। भारत का डायस्पोरा की आप जिस प्रकार से चिंता करते हैं, मैं आपका बहुत आभारी हूँ। ऐसे से आपका सही है कि हम फ्री ट्रेड एग्रीमेंट को लेकर के बहुत ही उत्सुक हैं और शायद जैसा आपने मुझे निमंत्रित किया है कनाडा आने के लिए, मेरा भी प्रयास है कि इसी वर्ष में आऊँ और मेरे आने से पहले ही हम इस एग्रीमेंट को पूरा करें। हम टेक्नोलॉजी के अंदर बहुत कुछ आगे करना चाहते हैं। एनर्जी सिक्योरिटी में कनाडा हमारा बहुत बड़ा पार्टनर बन सकता है। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी एवियन् इत्यत्र एव ब्रिटेन प्रधानमन्त्रिणा कीर् स्टार्मर् इत्येतेन सह द्विपक्षीयं मेलनमपि कृतवान्। प्रधानमन्त्री मोदी उक्तवान् यत् एवियन् नगरे प्रधानमन्त्रिणा कीर् स्टार्मर् इत्येतेन सह उत्तमं सार्थकं च मेलनं जातम्। भारत ब्रिटेन सम्बन्धेभ्यः विगतवर्षम् अत्यन्तं महत्त्वपूर्णम् उपलब्धियुतं च अवर्तत। अनतिचिरमेव जातया व्यापारसहमत्या उभयोः देशयोः मिथः आर्थिकसहयोगस्य अनेके नूतनाः अवसराः उद्घटिताः सन्ति। सहैव असौ विज्ञापितवान् यत् एतस्मिन् मेलनक्रमे आवयोः चर्चा परस्परं सहभागिताक्रमे गतिवर्धनक्रमे केन्द्रिता आसीत्। नेतृभ्यां नवाचार, कृत्रिमबुद्धिमत्ता, कौशलविकास, खेल प्रभृतिषु क्षेत्रेषु युगपत् कार्याचरणमार्गाः चर्चिताः इति। तत्र हि प्रधानमन्त्री नरेन्द्र मोदी एवियन् नगरे एव शिखरसम्मेलनम् अतिरिच्य संयुक्तारबामीरातस्य राष्ट्रपतिं शेख मोहम्मद बिन जायद अल नाह्यान इत्येतमपि मिलितवान्। उभयोः नेत्रोः मध्ये मिथः परस्परं सहयोगवर्धनपरा चर्चा समजायत। प्रधानमन्त्री मोदी उक्तवान् यत् महामहिम शेख मोहम्मद बिन जायद अल नाह्यान इत्येतेन सह तदीयं मेलनम् उत्तमम् आत्मीयं च आसीत्। केन्द्रीय गृहमन्त्रिणः अमितशाहस्य अध्यक्षतायां जाते महत्वपूर्णे उपवेशने आबहोः कालात् लम्बितायाः किशाउ इति बहुउद्देशीय सेतुबन्धपरियोजनायाः क्रियान्वयने सहमतिः जाता। उपवेशने हिमाचल प्रदेश, उत्तराखण्ड, दिल्ली, उत्तर प्रदेश, हरियाणा, राजस्थान इत्येतैः राज्यैः एतस्यै परियोजनायै सहमतिपत्रेषु हस्ताक्षरार्थम् अनुमतिः प्रदत्ता।
केन्द्रप्रशासनेन प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे संवादतः समाधानम् इत्येतस्यां दिशि एतत् सर्वमपि महत्त्वपूर्णोपलब्धिरूपं विज्ञापितम्। तत्र हस्ताक्षरे सन्धिपत्रे एतस्मिन् हस्ताक्षराणाम् अनन्तरं परियोजना एषा अन्तिमानुमोदनार्थं केन्द्रीयमन्त्रिमण्डलस्य समक्षम् उपस्थापयिष्यते। उपवेशने एतदपि निर्धारितं जातं यत् परियोजनायाः जलतत्त्वगतस्य व्ययस्य 90% भागं केन्द्रप्रशासनं निर्वक्ष्यति। अपरत्र अवशिष्टं 10% वित्तीयभारः 6 राज्यैः निर्वक्ष्यते इति। केन्द्रीय गृहमन्त्री अमित शाहः गतदिने दिल्ली स्थितानां पर्णकुटी सन्निवासानां पुनर्वास पुनर्स्थापन सम्बद्धस्य उच्चस्तरीयोपवेशनस्य अध्यक्षतां कृतवान्। तत्र उपवेशने पर्णकुटी सन्निवासवासिभ्यः सुष्ठु स्थायी आवासोपलब्धिम् अथ पुनर्वास योजनायाः प्रभावी क्रियान्वयनम् अभिलक्ष्य चर्चा समाचरितं गता। उपवेशने केन्द्रीयावास नागरकार्यमन्त्री, दिल्ल्याः उपराज्यपालः, मुख्यमन्त्री अथ केन्द्र दिल्ली प्रशासनयोः वरिष्ठाधिकारिणः उपस्थिताः आसन्। प्रधानमन्त्री नरेन्द्र मोदी जून मासस्य 21 दिनाङ्के आयोजयिष्यमाणात् 12 अन्ताराष्ट्रिय योग दिवसात् प्राक् देशस्य ग्रामप्रधानान् प्रति पत्रं विलिख्य ग्रामीणस्तरे योगसंवर्धनार्थम् आग्रहं कृतवान्। ध्येयं यत् ऐषमः योगदिवसस्य विषयः अस्ति स्वस्थायुषे योगः इति। प्रधानमन्त्री मोदी ग्रामप्रधानेभ्यः कथितवान् यत् ते निज निज क्षेत्राणाम् आङ्गनवाड़ी केन्द्रेषु, आयुष्मानारोग्यमन्दिरेषु, पञ्चायत् भवनेषु, विद्यालयेषु अथ अन्येषु अपि सामुदायिकस्थलेषु योगकार्यक्रमाणां सफलायोजने सक्रियं सहयोगं कुर्वन्तु। असौ कथितवान् यत् अस्माकं ग्रामाः स्वस्थ शक्त समृद्ध विकसित राष्ट्रस्य आधारभूताः सन्ति। परिवाराः यदा योगम् आश्रयिष्यन्ति तदा एव अस्माकं समाजः अधिकः स्वस्थः ऊर्जावान् च भविष्यति। भारतस्य एषा महान् परम्परा वैश्विकस्तरे व्यापकस्वीकार्यतां प्राप्तवती। एतादृशे समये अस्माकं दायित्वमस्ति यत् योगलाभेन समाजस्य अन्तिमः अपि व्यक्तिः लाभान्वितः स्यात्। विदेशवार्तायां संयुक्तराज्य अमेरिका ईरान शान्तिसन्धिपराः अनुबन्धाः शीघ्रमेव सार्वजनिकाः करिष्यन्ते। ईरान देशस्य परमाणुकार्यक्रमे अथ हिजबुल्ला इस्राएल संघर्षे तत्र एतत् प्रकरणं निरुद्धमस्ति इति अवधातव्यम्। क्रीडावार्तायां भारत-अफगानिस्तान दलयोः मिथः एकदिवसीय क्रिकेट क्रीडा श्रृङ्खलायाः अन्तर्गतं द्वितीया स्पर्धा अद्य जायेत। एतस्यां स्पर्धायां शुभमन गिल इत्येतस्य नेतृत्वे श्रृङ्खलां जेतुं भारतीयं दलं क्रीडाङ्गणम् अवतरेत्। एतेन सहैव एतद्वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।